अथो पंचदशोऽध्यायः श्री पुरुषोत्तमयोग श्री भगवानुवाच ऊर्ध्वमूलमधः शाखमस्मत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्च ऊर्ध्वं प्रसुतास्तस्य शाखा गुणप्रवरधा विषयप्रवालः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धेन मनुष्यलोके नरोपमस्मेह तथोपलभ्यते नन्तो न चाति न च सम्प्रतिष्ठा अस्मत्थमेनं सुविरूढमूलमसङ्गशस्त्रेण दृढेन चित्वा तथा पदं तत्परिमागितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवरति प्रसुता पुराणी निर्माणमोहजितसङ्गदोषा अध्यात्मनित्याभिनिवृत्तकामाः दम्भेर्विमुक्ता सुखदुःखसंज्ञै गच्छन्ति मूढा पदमङ्गयं तद्वासयते सूर्यो न शशाङ्को न पावकः यत्पादनिवर्तन्ते तत्धामं परमं मम ममैवांशो जीवलोके जीवभूतः सनातन मनसष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्वा पृच्छ्वात्मतिस्परः गृहेत्वैतानि संयाति वायुगन्धानि वासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते उत्क्रामन्तस्थितं वापि भुञ्जानं वा गुणान्वितं निमोढानानुपश्यन्ति